जय देव जय मंगलमूर्ते दीपाटी मंगी कुरु पूजां सुमुहूर्ते जय देव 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 विघ्नध्वान्त विनाशन सत्कर्मुख कमलम् दिव्यज्ञानानन्दितमेकामलनगनम् मोदकमोदम् देवम् जय मङ्गलसदनम् वाञ्छितफलदम् वन्दे स्तम्भीरमवदनम् जय देव जय देव जय देव जय देव जय मङ्गलमूर्ते दीपाटी मङ्गी कुरु पूजां सुमुहूर्ते जय देव जय देव भ्रमदलिकुम्भम् शुण्डास्तम्भितमददम्बम् सिन्दूरारुणशोभम् कृतरिपुसंशोभम् शङ्करवंशस्तम्भम् निर्जितमददम्बम् व्यापितसकलारम्भम् वन्दे बृहन्महिमम् जय देव जय देव जय देव जय देव जय मङ्गलमूर्ते